ओम श्री गणेशाय नमः। ओम नमः शिवाय। श्री शिव सहस्रनाम स्तोत्रम्। अस्य श्री शिव सहस्रनाम स्तोत्र मंत्रस्य नारायण ऋषिः श्री शिवो देवता अनुष्टुप् छन्दः श्री शिवो बीजम् श्री शिवो बीजं गौरी शक्ति श्री शिव प्रत्यर्थम जपे विनियोगः। ओम ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलांगं परशु मृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृतिं वसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं। वासुदेववाच ततः स प्रयतो भूत्वा ममतात युधिष्ठिर प्राञ्जलिः प्राह विप्रर्षिर्नाम संग्रहमादितः उपमन्युर्वाच ब्रह्मप्रोक्तैर्ऋषिर्प्रोक्तैर्वेदाङ्गसम्भवैः सर्वलोकेषु विख्यातं स्तुत्यं स्तोष्यामि नामभिः महद्भिर्विहितैः सत्यैः सिद्धैः सर्वार्थसाधकैः ऋषिणा तण्डिना भक्त्या कृतैर्वेदकृतात्मना यथोक्तैः साधुभिः ख्यातैर्मुनिभिस्तत्त्वदर्शिभिः प्रवरं प्रथमं स्वर्ग्यं सर्वभूतहितं शुभम् श्रुतैः सर्वत्र जगति ब्रह्मलोकावतारितैः सत्यैस्तत्परमं ब्रह्म ब्रह्मप्रोक्तं सनातनम् वक्षे यदकुलश्रेष्ठ शृणुष्वावहितोपम वरऐनं भवं देवं भक्तस्त्वं परमेश्वरं तेन ते श्रावयिष्यामि जत तद ब्रह्म सनातनं न शक्यं विस्तराद कृतस्नं वक्तुं सर्वस्य केनचित् युक्तेनापि विभूतीनामपि वर्षशतैरपि यस्यादिर्मध्यमन्तं च सुरैरपि न गम्यते कस्तस्य सकृयाद वक्तुं गुणान् कातर्ष्णेन माधव किं तु देवस्य महतः संक्षिप्तार्थपदाक्षरं शक्ति तच्चरितं वक्ष्ये प्रसादात् तस्य धीमतः अप्राप्य तु ततोऽनुज्ञां न शक्यः स्तोतुमीश्वरः यदा तेनाभ्यनुज्ञातः स्तुतो वै स तदा मया अनादिनिधनस्याहं जगद्योनिर्महात्मनः नाम्नां कश्चित् समुदेशं वक्ष्याम्यव्यक्तयोनिनः वरदस्य वरेण्यस्य विश्वरूपस्य धीमतः शृणुनाम्नां च यं कृष्ण यदुक्तं पद्मयोनिना दश नाम सहस्राणि यानि याः प्रपितामह तानि निर्मथ्य मनसा दध्नो घृतमियोद्भूतं मियोद्धृतं गिरेः सारं यथा हेम पुष्पसारं यथा मधु घृतात् सारं यथा मण्डस्तथैतत् सारमुद्धृतं सर्वपापापहरमिदं चतुर्वेदसमन्वितं प्रयत्नेनाधिगन्तव्यं धार्य च प्रयतात्मना माङ्गल्यं पौष्टिकं चैव रक्षोघ्नं पावनं महता इदं भक्ताय दातव्यं श्रद्धानास्तिकाय च नास्य श्रद्धानरूपाय नास्तिकाय जितात्मने यस्याभ्यसूयते देयं कारणात् मानमीश्वरं स्वकृष्ण नरकं याति सह पूर्वैः सह सहात्मजैः इदं ध्यानमिदं योगमिदं ध्येयमनुत्तमम् इदं जप्यमिदं ज्ञानं रहस्यमेदम् उत्तमं जङ्ज्ञात्वान्तकालेऽपि गच्छेत परमां गतिं पवित्रं मङ्गलं मेध्यं कल्याणमिदमुत्तमम् इदं ब्रह्मा पुरा कृत्वा सर्वलोक पितामह सर्वस्त्वानां राजत्वे दिव्यानां समकल्पयत तदा प्रभृति चैवा यमीश्वरस्य महात्मनः
अस्तवराजेति ख्यातो जगतयमर पूजितः ब्रह्मलोकादयं स्वर्गे अस्तवराजो अवतारितः जतस्तण्डिः पुरा प्राप तेन तण्डीकृतो भवत स्वर्गाच्चैवात्र भूर्लोकं तण्डिना ह्यवतारितः सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं निगदिष्ये महाबाहो अस्तवानामुत्तमम् अस्तवम् ब्रह्मणामपि जदब्रह्म पराणामपि जत्परं तेषामपि जत तेजस्तपस्सामपि जत्तपः शान्तानामपि जः शान्तो द्युतीनामपि या द्युतिः दन्तानामपि जो दान्तो धीमतामपि या च धीः देवानामपि जो देवः ऋषीणामपि जस्तवृषिः यज्ञानामपि जो यज्ञः शिवानामपि जः शिवः रुद्राणामपि जो रुद्रः प्रभाप्रभतामपि योगिनामपि जो योगी कारणानां च कारणम् यतो लोकाः सम्भवन्ति न भवन्ति जतः पुनः सर्वभूतात्मभूतस्य हरस्यामित तेजसः अष्टोत्तरसहस्रं तु नाम्नां सर्वस्य मे शृणु यच्छ्रुत्वा मनुज व्याघ्रः सर्वान् कामान् वाप्स्यसि। स्तोत्रम् स्थिरः स्थाणुः प्रभुर्भीमः प्रवरो वरदो वरः सर्वात्मा सर्वविख्यातः सर्वः सर्वकरो भवः जटी चर्मी शिखण्डी च सर्वांगः सर्वभावनः हरश्च हरिणाक्षश्च सर्वभूतहरः प्रभु प्रवृत्तिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः अश्मशानवासी भगवान् खचरो गोचरोर्दनः अभिवाद्यो महाकर्मा तपस्वी भूतभावनः उन्मत्त भेष प्रच्छन्नः सर्वलोक प्रजापति महारूपो महाकायो वृषरूपो महाजसा महात्मा सर्वभूतात्मा विश्वरूपो महाहनु लोकपालो अंतर्हितात्मा प्रसादो हयगर्धभि पवित्रं च महंश्चैव नियमो निमाश्रितः सर्वकर्मा स्वयंभूत आदिरादिकरो निधि सहस्राक्षो विशालाक्षः सोमो नक्षत्र साधकः चंद्रः सूर्यः शनिः केतुर्ग्रहो ग्रहपतिर्वरः अत्रिरत्र्या नमस्कर्ता मृगबाणार्पणो नघः महातपा घोरतपा अदीनो दीन साधकः संवत्सर करो मंत्र प्रमाणं परमं तपः योगी योज्यो महाबीजो महारेता महाबलः स्वर्णरेता सर्वज्ञ सुबीजो बीजवाहनः 10 बाहुत्वनिमिषो नीलकंठ उमापति विश्वरूपः स्वयं श्रेष्ठो बलवीरो बलोगणः गणकर्ता गणपतिर दिग्वासाः कामेव च मंत्रवित् परमो मंत्रः सर्वभावकरो हरः कमंडलुधरो तन्धन्वी बाणहस्तः कपालवान् असनी शतग्नि खड्गी पटीसी चायुधि महान् श्रुवा हस्तः सुरूपश्च तेजस्तेजस्करो निधि उष्णीषी च सुवक्त्रश्च उदग्रो विनतस्तथा दीर्घश्च हरिकेशश्च सुतीर्थः कृष्णेव च श्रृगालरूपः सिद्धार्थो मुण्डः सर्वशुभङ्करः अजश्च बहुरूपश्च गन्धधारी कपर्द्यपि ऊर्ध्वरेता ऊर्ध्वलिङ्ग ऊर्ध्वसायी नभस्थलः त्रिजटी चिरवासाश्च रुद्रः सेनापतिर्विभु अहश्चरो नक्तं चरस्तिग्मन्युः सुवर्चसः गजः दैत्यः कालो लोकधाता गुणाकरः सिंहशार्दूलरूपस्य आर्धचर्माम्बरामृतः कालजोगी महानादः सर्वकामचतुष्पथः निशाचरः प्रेतचारी भूतचारी महेश्वरः बहुभूतो बहुधरः स्वरभानुरमितो गतिः नृत्य प्रियो नित्य नर्तो नर्तकः सर्वलालसः घोरो महातपः पाशो नित्यो गिरिरुहो नभः सहस्रहस्तो विजयो व्यवसायो ह्यतन्द्रितः अधर्षणो धर्षणात्मा यज्ञः कामनाशकः दक्ष जागापहारी च सुसहो मध्यमस्तथा तेजोपहारी बलः मुदितो अर्थो अजितो वरः गंभीर घोषो गंभीर बलवाहनः
न्यग्रोधरूपो न्यग्रोधो वृक्षकर्णस्थितिर्विभु सुतीक्ष्णदशंश्चैव महाकायो महाहनः विश्वक्सेनो हरिर्यज्ञः संजुगापिडवाहनः तीक्ष्णतापस्य हर्यस्व सहायः कर्मकाल्वित विष्णुप्रसादितो यज्ञः समुद्रो बडवामुखः हुतासन सहायश्च प्रशान्तात्मा हुतासनः उग्रतेजा महातेजा जन्यो विजयकालवित ज्योतिषामयनं सिद्धि सर्वविग्रह एव च शिखी मुंडी जटी ज्वाली मूर्तिजो मूर्धगो बलि बेणवी पणवी ताली खली काल कटंकटः नक्षत्र विग्रह मतिर्गुण बुधिर्लयो गमः प्रजापतिर्विश्वबाहुर्विभागः सर्वगोमुखः विमोचनः सुसरणो हिरण्यकवचोद्भवः मेढ्रजो बलचारी च महीचारी श्रुतस्तथा सर्वतुर्यनिनादी च सर्वातोद्य परिग्रह व्यालरूपो गुहावासी गुहोमाली तरंगवित त्रिदशस्त्रिकालधृक कर्म सर्वबंध विमोचनः बंधनस्त्वा सुरेन्द्राणां युधि शत्रुविनाशनः सांख्य प्रसादो दुर्वासाः सर्वसाधु निसेवितः प्रस्कंदनो विभाग्यो तुल्यो यज्ञ विभागवित सर्ववासः सर्वचारी दुर्वासा वासोमरः हैमो हेम करो यज्ञ सर्वधारी धरोत्मः लोहिताक्षो महाक्षश्च विजयाक्षो विशारदः संग्रहो निग्रह कर्ता सर्वचीरनिवासनः मुख्यो मुख्यस्य देहस्य कालिः सर्वकामदः सर्वकालप्रसादस्य सुबलो बलरूपधृक सर्वकामवरश्चैव सर्वदः सर्वतोमुखः आकाश निर्विरूपस्य निपाति ह्यवसः खगः रौद्ररूपो असुरादित्यो बहुरश्मिः सुवर्चसी वसुवेगो महावेगो मनोवेगो निशाचरः सर्ववासी श्रियावासी उपदेशकरो करः मुनिरात्मनिरालोकः संभग्नश्च सहस्रदः पक्षी च पक्षरूपस्य अतिदीप्तो विशाम्पतिः उन्मादो मदनः कामो ह्यस्वथो अर्थकरोजसः वामदेवस्य वामस्य प्राग्दक्षिणस्य वामनः सिद्धयोगी महर्षिश्च सिद्धार्थ सिद्धसाधकः भिक्षुश्च भिक्षुरूपस्य विपुणो मृदुरव्ययः महासेनो विशाखस्य खष्टिभागो गवांपतिः वज्रहस्तश्च विस्कम्भी चमूस्तंभन एव च वृत्तावृत्तकरस्तालो मधुर्मधुकलोचनः वाचस्पत्यो वाजसनो नित्यमाश्रम पूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवित ईशान ईश्वरः कालो निशाचारी पिनाकवान् निमितस्थो निमितं च नन्दिर्नन्दिकरो हरिः नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः भगहारी निहन्ता च कालो ब्रह्मा पितामहः चतुर्मुखो महालिंगश्चारुलिंगस्तथैव च लिंगाध्यक्षः सुराध्यक्षो जोगाध्यक्षो जुगावः बीजाध्यक्षो बीजकर्ता अध्यात्मानुगतो बलः इतिहासः सकल्पस्य गौतमोऽथ निशाकरः दम्भो ह्यदम्भो वै दम्भो वस्यो वस्करः कलिः लोककर्ता पशुपतिर्महाकर्ता ह्यनौषधः अक्षरं परमं ब्रह्म बलवक्षाक्र एव च नितिर्ह्य नीतिः सुधात्मा शुद्धो मान्यो गतागतः बहुप्रसादः सुस्वप्नो दर्पणोऽथ त्वमित्रजित वेदकारो मन्त्रकारो विद्वान् समरमर्दनः महामेघनिवासी च महाघोरो वशीकरः अग्निज्वालो महाज्वालो अतिधूम्रो हुतो हविः
वृषणः शङ्करो नित्यं वर्चस्वी धूमकेतनः नीलस्तथाङ्गलुब्धस्य शोभनो निर्वग्रहः स्वस्तिदः स्वस्ति भावस्य भागी भागकरो लघु उत्संगस्य महांगस्य महागर्भपरायणः कृष्णवर्णः सुवर्णस्य इन्द्रियं सर्वदेहिनां महापादो महाहस्तो महाकायो महाजसाः महामूर्धा महामात्रो महानेत्रो निशालयः महान्तको महाकर्णो महोष्ठोश्च महानु महानासो महाकम्बुर् महाग्रीवः श्मशानभाक महावक्षा महोरस्को ह्यन्तरात्मा मृगालयः लंबनो लंबितोष्ठश्च महामायः पयोनिधि महादन्तो महादष्टो महाजिह्वो महामुखः महानखो महारोमा महाकोशो महाजटः प्रसन्नश्च प्रसादश्च प्रतयो गिरिसाधनः स्नेहनो स्नेहनश्चैव अजितश्च महामुनि वृक्षाकारो वृक्षकेतुरनलो वायुवाहनः गण्डली मेरुधामा च देवाधिपतिरेव च अथर्वशीर्षः समास्य सहस्रामितेक्षणः जजो पादभुजो गुह्य प्रकाशो जङ्गमस्तथा अमोघार्थः प्रसादस्य अभिगम्यः सुदर्शनः उपकारः प्रियः सर्वः कनकः काञ्चन छविः नाभिर्नन्दिकरो भावः पुष्करस्थपतिः स्थिरः द्वादशस्त्रासनाश्चाद्यो यज्ञो यज्ञसमाहितः नक्तं कलिश्यकालस्य मकरः कालपूजितः सगणो गणकारस्य भूतवाहनसारथिः भस्मशयो भस्मगुप्ता भस्मभूतस्तरुर्गणः लोकपालस्तथा लोको महात्मा सर्वपूजितः शुक्लस्त्रिशुक्लः सम्पन्नः शुचिर्भूतनिसेवितः आश्रमस्थः क्रियावस्थो विश्वकर्ममतिर्वरः विशालशाखस्ताम्रोष्टो आश्रमस्थः क्रियावस्थो विश्वकर्ममतिर्वरः विशालशाखस्ताम्रोष्ठो ह्याम्बुजालः सुनिश्चलः कपिलः कपीशः शुक्लः आयुश्चैव परोपरः गन्धर्वो ह्यतिस्तार्क्ष्यः सुविज्ञेयः सुशारदः परस्वधायुधो देवो अनुकारीषु बान्धवः तुम्बवीडो महाक्रोधोर्ध्वरेता जलेशयः उग्रो वंशकरो वंशो वंशनादो ह्यनिन्दितः सर्वाङ्गरूपो मायावी सुहृदो ह्यनिलो नलः बन्धनो बन्धकर्ता च सुबन्धन विमोचनः सजज्ञारिः सकामारिर्महाद्रष्टो महायुधः बहुधा निन्दितः सर्वः शङ्करः शङ्करोधनः अमरेशो महादेवो विश्वदेवः सुरारिः अहिर्बुधन्यो अनिलाभस्य चेकितानो हविस्तथा अजैकपास्य कापाली त्रिशङ्कुर्जितः शिवः धन्वन्तरिर्धूमकेतुः स्कन्दो वैश्रवणस्तथा धाता शक्रस्य विष्णुश्च मित्रस्त्वष्टा ध्रुवोधरः प्रभावः सर्वगो वायुरार्यमा सविता रविः उषङ्गुश्च विधाता च मान्धाता भूतभावनः विभुरवर्णविभावी च सर्वकामगुणावहः पद्मनाभो महागर्भश्चन्द्रवक्त्रो अनिलो नलः बलवांश्चोपशान्तश्च पुराणः पुण्यचञ्चुरिः कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः सर्वाशयो दर्भचारी सर्वेषां प्राणिनां पतिः देवदेवः सुखासक्तः सदसत सर्वरत्नवितः कैलासगिरिवासी च हिमवदगिरिसंश्रयः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः वणिजो वर्धकी वृक्षो बकुलश्चन्दनश्छदः सारग्रीवो महाजत्रुर्लोलश्च महौषधः सिद्धार्थकारी सिद्धार्थश्छन्दो व्याकरणोत्तरः सिंहनादः सिंहद्रष्टः सिंहगः सिंहवाहनः प्रभावात्मा जगत्कालस्थस्थालो लोकहितस्तरुः सारंगो नवचक्रां
कृष्णाङ्गः केतुमाली सभावनः भूतालयो भूतपतिर्होरात्रमनिन्दितः वाहिता सर्वभूतानां निलयस्य विभुरभवः अमोघः संयतो ह्यसु भोजनः प्राणधारणः धृतिमान् मतिमान् दक्षः सत्कृतस्य युगाधिपः गोपालिर्गोपतिर्ग्रामो गोचर्मवसनो हरिः हिरण्यबाहुश्च तथा गुहापालः प्रवेशिनां प्रकृष्टारीर्महाहर्षो जितकामो जितेन्द्रियः गान्धारस्य सुवासस्य तपः शक्तो रतिर्नरः महागीतो महानृत्यो ह्यप्सरो गणसेवितः महाकेतुर्महाधातुर्नैकसानुचरश्चलः आवेदनीयादेशः सर्वगन्धसुखावः तोरणस्तारणो वातः परिधिपतिखेचरः संयोगो वर्धनो वृद्धो अतिवृद्धो गुणाधिकः नित्य आत्मसहायस्य देवासुरपतिः पतिः जुगतश्च जुक्तबाहुश्च देवो दिवि सुपर्वणः आषाढस्य सुषाढस्य ध्रुवोऽथ हरिरोहरः वपुरावर्तमानेभ्यो वसुश्रेष्ठो महापथः शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः अक्षश्च रथयोगी च सर्वयोगी महाबलः समानमायो समामनाय अस्तीर्थदेवो महारथः निर्जीवो जीवनो मंत्रः शुभाक्षो बहुकर्कशः रत्नप्रभृतो रत्नांगो महार्णवनिपान्वित मूलं विशालो ह्यमृतो व्यक्ताव्यव्यक्तस्तपो निधि आरोहणो अधीरोहस्य शीलधारी महाजसाः सेनाकल्पो महाकल्पो योगो युगकरो हरिः युगरूपो महारूपो महानागहनो वधः न्याय निर्वपणः पादः पंडितो ह्यचलोपमः बहुमालो महामालः शशिहर सुलोचनः विस्तारो लवणः कुपस्त्रियुगः सफलोदयः त्रिलोचनो विसृणांगो मणिविद्धो जटाधरः बिन्दुर्विसर्ग सुमुख सरः सर्वायुध सह निवेदन सुखाजातः सुगंधारो महाधनु गंधपाली च भगवानुत्थानः सर्वकर्मणां मंथानो बहुलो वायुः सकलः सर्वलोचनः तलस्तालः करस्थाली ऊर्ध्व संहननो महान् छत्रं सुछत्रो विख्यातो लोक सर्वाश्रयः क्रमः मुंडो विरूपो विकृतो दंडी कुंडी विकुर्वणः हर्यक्ष ककुभो वज्री शतजिह्वः सहस्रपात सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः सहस्रबाहु सर्वांगः शरण्यः सर्वलोककृत पवित्रं त्रिककुन्मन्त्रः कनिष्ठः कृष्णपिङ्गलः ब्रह्मदण्ड विनिर्माता शतघ्निपाश शक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गभास्तिर्ब्रह्मकृद ब्रह्मी ब्रह्मविद ब्राह्मणो गतिः अनन्तरूपो नैकात्मा तिग्मतेजाः स्वयं भुवः ऊर्ध्वगात्मा पशुपतिर्वातरंहा मनोजवः चंदनी पद्मनालाग्रह सुरभ्यूतरणो नरः कर्णिकार महास्त्रग्वी नीलमौलिः पिनाकधृत उमापतिरुमाकान्तो जाह्नवी धृदुमाधवः बरोबराहो वरदो वरेण्यः सुमहास्वनः महाप्रसादो दमनः शत्रुहा श्वेतपिङ्गलः पीतात्मा परमात्मा च प्रयतात्मा प्रधानधृत सर्वपार्श्वमुखस्त्रयक्षो सर्वसाधारणो वरः चराचरात्मा सूक्ष्मात्मा अमृतो गो वृषेश्वरः साध्यर्षिर्वसुरादित्यो विवस्वान् सवितामृतः व्यासः सर्गः सुसंक्षेपो
विस्तरः पर्ययो नरः ऋतुः संवत्सरो मासः पक्षः संख्या समापनः कलाः काष्ठा लवामात्रा मुहूर्ताः छपाः क्षणाः विश्वक्षेत्रं प्रजाबीजं लिङ्गमाद्यस्तु निर्गमः सद व्यक्तं व्यक्तं पिता माता पितामह स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिभिष्टपं निर्वाणम् आह्लादनश्चैव ब्रह्मलोकः परागतिः देवासुरविनिर्माता देवासुरपरायणः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रणीः देवातिदेवो देवर्षिर्देवासुरवरप्रदः देवासुरेश्वरो विश्वो देवासुरमहेश्वरः सर्वदेवमयो चिन्त्यो देवतात्मा आत्मसंभवः उद्भीत त्रिविक्रमो वैद्यो बिरजो निर्जो मरः ईड्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः विबुधोऽग्रवरः सूक्ष्मः सर्वदेवस्तपोमयः सुयुक्तः शोभनो वज्री प्रसानां प्रभो व्ययः गुहः कान्तो निजः सर्गः पवित्रं सर्वपावनः शृङ्गे शृङ्गप्रियो बभ्रु राजराजो निरामयः अभिरामः सुरगणो विरामः सर्वसाधनः ललाटाक्षो विश्वदेवो हरिरो ब्रह्मवर्चसः अस्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः सिद्धार्थः सिद्धभूतार्थो अचिन्त्यः सत्यव्रतः शुचिः व्रताधिपः परं ब्रह्म भक्तानां परमागतिः विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीर्वर्धनो जगत फलश्रुति यथा प्रधानं भगवानीति भक्त्या स्तुतो मया जन्म ब्रह्मादयो देवा विदुस्तत्त्वेन नरसयः अस्तोत्तव्यमर्च्यं वन्द्यं च कः स्तोष्यति जगत्पतिं भक्त्या त्वेयं पुरस्कृत्य मया यज्ञपतिर्विभुः ततोऽभ्यनुज्ञां सम्प्राप्य स्तुतो मतिमताम्बरः शिवमेभिः स्तुवन् देवं नामभिः पुष्टिवर्धनैः नित्ययुक्तः शुचिर्भक्तः पाप्नोत्यात्मानमात्मना एतद्धि परमं ब्रह्माधिगच्छति ऋष्यश्चैव देवाश्च अस्तुवनतेन तत्परं स्तूयमानो महादेवस्तुष्यते नियतात्मभिः भक्तानुकम्पी भगवानात्मसंस्थाकरो विभुः तथैव च मनुष्येषु ये मनुष्याः प्रधानतः आस्तिकाः श्रद्धानाश्च बहुभिर्जन्मभिस्तवैः भक्त्या ह्यन्यन्मीशानं परं देवं सनातनं कर्मणा मनसा वाचा भावेनामित तेजसः शयाना जाग्रमाणाश्च व्रजन्नोपविंशंस्तथा उन्मीशन निमिषंश्चैव चिन्तयन्तः पुनः पुनः शृण्वन्तः श्रावयन्तश्च कथयन्तश्च ते भवम् अस्तुवन्तः स्तूयमानस्य तुष्यन्ति च रमन्ति च जन्मकोटिसहस्रेषु नाना संसारजोनिषु जन्तोर्विगतपापस्य भवे भक्तिः प्रजायते उत्पन्ना च भवे भक्तिरनन्या सर्वभावतः भाविनः कारणे चास्य सर्वयुक्तस्य सर्वथा एतद्देवेषु दुष्प्रापं मनुष्येषु न लभ्यते निर्विघ्ना निश्चला रुद्रे भक्तिरव्यभिचारिणी तस्यैव च प्रसादेन भक्तिरुत्पद्यते नृणां येन यान्ति परां सिद्धिं तद्भावगतचेतसः ये सर्वभावानुगताः प्रपद्यन्ते महेश्वरं परप्रन्नवत्सलो देवः संसारात् तान् समुद्धरेत एवमन्ये विकुर्वन्ति देवाः संसारमोचनं मनुष्याणामृते देवं नान्या शक्तिस्तपोबलम् इति तेनेन्द्रकल्पेन भगवान् सदपतिः कृतिवासः सुतः कृष्णः तण्डिना शुभबुधिना अस्तवमेतं भगवतो ब्रह्मा स्वयं धारयत गीयते च स बुधेत ब्रह्मा शङ्कर सन्निधौ इदं पुण्यं पवित्रं च सर्वदा पापनाशनं योगदं मोक्षदं चैव स्वर्गदं तोषदं तथा एवमेतत्पठन्ते ज एकभक्त्या तु शङ्करं ज्यागतिः साङ्ख्ययोगानां व्रजन्ते तां गतिं तदा अस्तवमेतं प्रयत्नेन सदा रुद्रस्य सन्निधौ अब्धमेकं चरेद भक्तः
पाप्नुयादीप्सितं फलं स्वर्गमारोग्यमायुष्यं धन्यं वेदेन संहितं नास्य विघ्नं विकुर्वन्ति दानवाः यक्षराक्षसाः पिशाचा यातु धाना वा गुह्यका भुजगायपि जः पठेत् शुचिः पार्थ ब्रह्मचारी जितेन्द्रियः अभग्न जोगी वर्षम तु सोस्वमेध फलम लभेत। श्री महाभारते अनुशासन पर्वणि श्री शिव सहस्रनाम स्तोत्रम संपूर्णम। ओम परब्रह्म परमात्मने नमः।